Welcome to EPG Pathashala. EPG Pathashalayam Bhavatam Samesham Hardam Swagatam Vyaharami. Aham B.V. Venkataramanaha Karnataka Samskrita Vishwavidyalaye Sahacharya Padam Alankurvanaha Bhavatam Purataha Laghumanjusha Granthe Shakti Prakarane Parishishta Nirupanam Iti Shirshakam पाठम उपस्थापयितुम यहागतोस्मि। प्रिय छात्राः, एतावत् पर्यन्तं शक्ति प्रकरणम् अधिकृत्य आहत्य 8 पाठाः श्रुताः भवद्भिः। इदानीम् अयम् अन्तिमः पाठः पाठ्यते। अस्मिन् पत्रे शक्ति लक्षणा व्यञ्जना प्रकरणानीति 3 प्रकरणानि वर्तन्ते। तेषां समेषामयम् अन्तिमो नास्ति। समेषामयम् अन्तिमः पाठः इति न भ्रमितव्यम्। अपि तु शक्तिप्रकरणस्यैव अयम् अन्तिमः पाठः। अतः पत्रं तु अनुवर्तते एव। प्रकरणस्य आरम्भे शक्तिस्वरूपमधिकृत्य विचारः कृत इति तस्य पाठस्य शक्तिस्वरूपनिर्णयः इत्येव शीर्षकं प्रदत्तम्। अनन्तरं शक्तिग्राहकं तादात्म्यमधिकृत्य विचारः कृत इति तस्य पाठस्य शक्तिग्राहकनिर्णयः इति शीर्षकं प्रदत्तम्। तथैव येषु पाठेषु यो विचारः अधिकृतः तदनुरोधेनैव शीर्षकाणि दत्तानि। यथा विगते पाठे आर्यम्लेच्छाधिकरणमधिकृत्य विचारः कृत इति तस्य पाठस्य आर्यम्लेच्छाधिकरणनिरूपणम् इति शीर्षकं च श्रुतं भवद्भिः। किन्तु प्रकृतस्य पाठस्य किं शीर्षकं दातव्यम् इति विचारे परिशिष्टनिरूपणम् इत्येव युक्तमिव भाति। यतोहि अयम् अन्तिमः पाठ इति नात्र विशिष्य एकं विषयमादाय विचारः क्रियते। किन्तु नागेशेन ग्रन्थस्य अन्ते कृताः विचाराः ये खण्डशो वर्तन्ते ते सर्वे एकत्र संगृह्य अत्र पाठे निक्षिप्ताः। तस्मादस्य पाठस्य परिशिष्टनिरूपणम् इति शीर्षकं प्रदत्तम्। प्रतिपाठं शीर्षकं दृष्ट्वा किमस्य पाठस्य उद्देश्यमिति छात्रैरेव स्वयं अनुमातुं शक्यमासीत्। परिशिष्टनिरूपणप्रकरणम् इति शीर्षकेण तावत् किं वा अस्मिन् पाठे बोध्यते, किमस्य पाठस्य मुख्यमुद्देश्यम् इति जिज्ञासा छात्राणां भवत्येव। परिशिष्टनिरूपणाख्ये पाठे अस्मिन् अपभ्रंशेषु शक्तिसाधनाय युक्तीनां प्रदर्शनं क्रियते। यद्यपि सप्तमे पाठे एव बहुविस्तरेण अपभ्रंशे शक्तिः साधिता अस्ति, तथापि तत्र अनुक्ताः युक्तयः नागेशेन प्रसङ्गवशात् अत्रोक्ताश्च युक्तयः अत्र पाठे प्रदर्श्यन्ते। अपभ्रंशेषु शक्तिसाधनावसरे साधुशब्दप्रयोगे धर्मो भवतीति महाभाष्यम् उद्धृत्य तत्रार्थे जैमिनि संवादोऽपि प्रदर्श्यते। एवं महता प्रयासेन सप्तमे पाठे, अष्टमे पाठे, प्रकृते पाठे च अपभ्रंशेषु शक्तिः साधिता भवति। एवं रीत्या इष्टसंग्रहस्तु कृतः, किन्तु बाधकपरिहारो न कृतः। अतः यथा अपभ्रंशे शक्तिस्वीकारे आर्यम्लेच्छाधिकरणविरोधमुद्भाव्य परिहारः कृतः, तथा शक्तौ स्वीकृतायां प्रसक्तदोषाणां निवारणं कर्तव्यं, तच्च एतावता न कृतमिति तदपि पाठे अस्मिन् क्रियते। अन्ते शक्तिविभागप्रदर्शनेन शक्तिनियामकानां च प्रदर्शनेन पाठोऽयं समाप्तिमेष्यति। तावता शक्तिप्रकरणमपि समाप्तिमेष्यति। छात्राः, मया इदानीमेव उक्तं यत् विगतेषु पाठेषु शक्तौ साधितायां नाम अपभ्रंशेषु शक्तौ साधितायामपि नागेशेन पूर्वमनुक्ताः
अर्थाः युक्तयः अत्र सन्दर्भे प्रदर्शिताश्च पाठेऽस्मिन् उपस्थाप्यन्ते इति। तदनुरोधेन अपभ्रंशे शक्तिसाधकानि युक्त्यन्तराणि इदानीं पश्यामः। अपभ्रंशे शक्तिर्नास्ति अपि तु शक्तिभ्रमात् बोधो भवति इति पूर्वपक्षिणाम् आशयः। तत्तु न युज्यते, यतोहि शुक्तौ रजतभ्रमोत्तरं नेदं रजतम् इति बाधज्ञानं जायते। तेन बाधज्ञानेनैव पूर्वमुत्पन्नं शुक्तौ रजतज्ञानं भ्रमः इति भ्रमत्वनिश्चयो भवति। तथा प्रकृते कुत्रापि कस्यापि अपभ्रंशश्रवणोत्तरं नायं शब्दः शक्तिमान् इति वा अयं शब्दः शक्त्यभाववान् इति वा बाधबुद्धिर्न दृश्यते। एवं सति अपभ्रंशे शक्तिबुद्धिः कथम् अयथार्थात्मिका भवितुमर्हेत्? अपि च ऋषीणां तु कदापि भ्रमो न भवति इति सिद्धान्तः। एवं सति अपभ्रंशस्थले शक्तिर्नास्तीति निश्चयस्य पूर्वमेव सत्त्वेन तेषां ऋषीणाम् अपभ्रंशविषयकः शक्त्यभाववत्ता निश्चयः प्रमात्मकः वर्तते इति पर्यवसन्नम्। तथा सति अपभ्रंशश्रवणोत्तरं तेषां शक्तिभ्रमाभावात् न तेषां ततो बोधः स्यात्। अतो अपभ्रंशेषु शक्तिः स्वीकर्तव्यैव। अपि च प्रमाणं विषयसम्बद्धमेव ज्ञानं जनयति इति सर्वतन्त्रसिद्धम्। यथा चक्षुरिन्द्रियं घटेन सह संयोगेन सम्बद्धं सदेव घटं प्रकाशयति। अन्यथा अनियमेन पटं कुतो न प्रकाशयेत् इति प्रश्नः स्यात् इति प्रथमे पाठे एव सर्वैः ज्ञातम् अत्र भवद्भिः स्मर्तव्यञ्च। अतः साधुशब्दानाम् अर्थप्रकाशनाय अर्थैः सह सम्बन्धो अपेक्षितः। अयमेव च सम्बन्धः शक्त्याख्यः वाच्यवाचकभावापरपर्यायः इति सिद्धान्तितम्। अपभ्रंशानामपि अर्थप्रकाशकत्वं वर्तते इति अनुभवसिद्धोऽयं विषयः। अयञ्च अंशः विगतेषु पाठेषु विस्तरेण निरूपितश्च। एवं सति अर्थसम्बन्धं विना सोऽपि कथमर्थं प्रकाशयेत्? तस्मात् साधुशब्द इव असाधुशब्दोऽपि शक्त्याख्येन सम्बन्धेनैव अर्थसम्बद्ध इति मन्तव्यमिति तत्रापि शक्तिः सिद्ध्यति। अपभ्रंशेषु शक्तेः सत्त्वादेव महाभाष्यकृता पस्पशाह्निके गौरिति शब्दस्य अर्थे बहवो अपभ्रंशाः गावी गोणी गोपोतलिकेत्येवमादयः इत्युक्तम्। तत्र स्पष्टमस्ति, पश्यन्तु, गौरिति शब्दस्य अर्थे एते अपशब्दाः वर्तन्ते इति। अर्थे इति सप्तम्याः निरूपितत्वमर्थः। तथा च अर्थनिरूपितशक्तिमन्तः अपभ्रंशाः इति भाष्ये स्पष्टमेव प्रतिपादितम्। एवं भाष्यकृता अपभ्रंशे शक्तिस्वीकारादेव साधु असाधुशब्दयोः वैलक्षण्याय धर्मार्थं साधुशब्दः प्रयोक्तव्यः इति समानायामर्थावगतौ शास्त्रेण धर्मनियमः क्रियते इति वार्तिकेन प्रतिपादितम्। यदि अवभ्रंशेषु शक्तिर्न स्यात् तदा शक्तिविरह एव उभयोः वैलक्षण्यसम्पादकः स्यात्। किमर्थं धर्मार्थत्वपर्यन्तम् अनुधावनं कर्तव्यं भाष्यकृता? तस्मादपि भाष्यात् अपभ्रंशेषु शक्तिः सिद्ध्यति। अत्रेवं शङ्का स्यात्, एवं सति जैमिनीय सूत्रविरोधो वर्तते। तदशक्तिश्चानुरूपत्वादिति सूत्रेण महर्षिः प्रतिपादयति यत्
తేషాం అపభ్రంశానాం అశక్తిః శక్తివిరహః శక్తివిరహే సప్త్యపి అర్థప్రప్త్యః కథం భవతీతి శంకాయాముక్తం అనురూపత్వాదితి సాధుశబ్దేన సహ సాదృశ్యాదిత్యర్థః. ఏవం విరోధే జాగర్తి సతి కథమపభ్రంశేషు శక్తిస్వీకార్యా ఇది చేత్ తస్య సూత్రస్య తథా అర్థో నాస్తి. తస్య చ సూత్రస్య ఇత్థం అర్థకల్పనా కర్తవ్యా యత్ తేషాం సాధుశబ్దానామేవ అశక్తిః అశక్త్యా ఉచ్చారణం అనురూపత్వాత్ అర్థతశ్చ అవయవతశ్చ అనురూపత్వాదిత్యర్థః. తథా చ నేదం సూత్రం అపభ్రంశే శక్తి సాధనే బాధకం భవతి. ఏతావత్ పర్యంతం యదుక్తం సాధుశబ్దాః ధర్మార్థమేవ ప్రయోక్తవ్యాః నతు అర్థప్రత్యాయనాయ. అర్థప్రత్యాయనం తు అపశబ్దేనపి భవితుమర్హతి ఇతి తత్రార్థే జైమినీయ సూత్రమపి సంవాది వర్తతే. తథా చ సూత్రం శబ్దే ప్రయత్న నిష్పత్తేరపరాధస్య భాగిత్వం ఇతి. శబ్దే ప్రయత్న నిష్పత్తేరపరాధస్య భాగిత్వం ఇతి. తస్య సూత్రస్య అర్థః తదుత్థాన సందర్భశ్చ ఇత్థం వర్తతే. తత్ శబరస్వామి పంక్తిభిరేవ అహం అనువదామి. కిమత్ర ఏకః శబ్దః అవిచ్ఛిన్న పారంపర్యః అర్థావిధాయీ ఇతరే అపభ్రంశాః ఉత సర్వే అనాదయః అర్థావిధాయినో వా ఇతి శంకాయాం సర్వేపి శబ్దాః అర్థం సాధయంతి అర్థాత్ అర్థం ప్రత్యాయయంతి అర్థప్రత్యాయనాయైవ ఏతే శబ్దాః ప్రయుజ్యంతే. గావ్యాద్యపభ్రంశేభ్యోపి సాస్నాదిమానర్థః ప్రతీయతే ఏవ. తస్మాత్ అర్థేన సహ సంబంధః వర్షశతేభ్యః ప్రాగపి అస్తి ఇతి మంతవ్యమేవ. తస్మాత్ సర్వే సాధవః సర్వైః భాషితవ్యం చ. న వ్యవతిష్ఠేత కశ్చిదేకः సాధుః ఇతరే అసాధవః ఇతి పూర్వపక్షः శబరస్వామినా ఉద్భావితः. కశ్చిదేక ఏవ సాధుః ఇతరే సర్వేప్యసాధవః ఇతి న వ్యవతిష్ఠేత ఇతి పూర్వపక్షः శబరస్వామిభిः భాష్యకృద్భిः స్వయం ఉద్భావితः. అనేన చ పూర్వపక్షేణ జ్ఞాయతే యత్ అపభ్రంశానామపి అర్థప్రత్యాయకత్వం స్వీకృతం మీమాంసాదర్శనే ఇతి. తచ్చ అపభ్రంశేషు శక్తిం వినా నైవ సంగచ్చతే ఇతి అస్మత్పక్షే ఏవ పర్యవసానం జాయతే. ఏవం పూర్వపక్షం కృత్వా తతః సిద్ధాంతితం యత్ అన్యాయశ్చ అనేకశబ్దత్వం ఇతి. తస్య చ సూత్రస్య నైషన్యాయః యత్ సదృశాః సర్వేపి శబ్దాః అవిచ్ఛిన్న పారంపర్యా ఏవేతి. ప్రత్యయమాత్రదర్శనాత్ అభ్యుపగమ్యతే. సాదృశ్యాత్ సాధుశబ్దే అవగతే ప్రత్యయో అవకల్ప్యతే. తస్మాత్ అమీషాం ఏకో అనాదిః అన్యే అపభ్రంశా ఇత్యర్థః ఇది భాష్యకృతే ఏవ స్వయం సూత్రస్య అర్థः వ్యాఖ్యాతः. పునః తామేవ భాష్యపంక్తిం అనువదామి శృణ్వంతు. నైషన్యాయః యత్ సదృశాః సర్వేపి శబ్దాః అవిచ్ఛిన్న పారంపర్యా ఏవేతి. అనేన కథనేన సర్వేపి సాధవః ఇది వక్తుం న శక్యతే. సాదృశ్యమాత్రేణ సర్వేపి అవచ్ఛిన్న పారంపర్యా ఇది కథయితుం న శక్యతే. తస్మాద్ అంతే కిం ఉపసంహృతం భాష్యకృతా ఇతి పశ్యంతు. అమీషాం ఏకో అనాదిః అన్యే అపభ్రంశాః ఇది సూత్రస్య వ్యాఖ్యా కృతా. అమీషాం నామ సమానార్థకతయా దృష్టానాం అమీషాం శబ్దానాం మధ్యే ఏక ఏవ సాధుః అన్యే అపభ్రంశాః ఇది సూత్రస్య అర్థः శబరస్వామినా కృతः. తథా చ కేచిదేవ సాధవः న సర్వే ఇత్యర్థం మనసి నిధాయ సాధౌ ప్రయోక్తవ్యే
అసాధుచ్చారణం కథం ఇత్యాశంక్య శబ్దే ప్రయత్ననిష్పత్తేరపరాధస్య భాగిత్వం ఇది సూత్రేణ సమాహితం. శబ్దవిషయక ప్రయత్ననిష్పత్తేః అపరాధస్య యత్నాంతరకరణరూప వైపరీత్యస్య ఉచ్చారయితుః భాగిత్వం ఇత్యర్థకేన తేన సూత్రేణ కిం సిద్ధమితి చేత్ ప్రమాదాత్ గావ్యాదయః ప్రయుజ్యంతే. ఏవంచ అప్త సిద్ధాంత సూత్రేపి శబరస్వామినా యథా శుష్కే పతిష్యామీతి కర్దమే పతతి ప్రమాదాత్ తథా అపరాధాత్ అసాధుచ్చారణం ఇత్యుక్తం. ఏవంచ అస్మాత్ సిద్ధాంత సూత్రాత్ తద్వ్యాఖ్యాభూత భాష్యాచ్చ స్పష్టం ప్రతీయతే యత్ సాధుభిరేవ భాషితవ్యం అసాధుచ్చారణం తు కేవలం ప్రమాదవశాదేవ ఇతి. కింటు కుత్రాపి అపభ్రంశే శక్తి విరహః కంఠతః న భాష్యకృతా ఉక్తః నాపి సూత్రకృతా చ. తాభ్యాం సూత్రభాష్యాభ్యాం చ లభ్యతే యత్ సమానాయామర్థావగతో సాధుభిరేవ భాషితవ్యం ధర్మాయ ఇతి. భో ఛాత్రాః, ఏతావతా ప్రబంధేన అపభ్రంశేషు శక్తిః సాధిత. న కేవలం అత్రత్య ప్రబంధేన అపితు విగతేన పాఠేన అపి. తత్ర అత్ర చ ప్రతిపాదితరీత్యా అపభ్రంశేషు శక్తిస్వీకారే బాధకం కించిదస్తి. కిం తద్బాధకం ఇతి చేత్ అర్థవదధాతురప్రప్తయః ప్రాతిపదికం. ఇది సూత్రేణ అర్థవతాం శబ్దస్వరూపాణాం ప్రాతిపదిక సంజ్ఞా విధీయతే ఇది భవద్భిః జ్ఞాయతే ఏవ. తత్ర సూత్రే అర్థవత్వం నామ వృత్త్యా అర్థవిషయక బోధజనకత్వం. వృత్త్యా అర్థవిషయక బోధజనకత్వం. కా నామ వృత్తిః? వృత్తిశ్చ శక్తిలక్షణాన్యతరరూపా ఇది సర్వతంత్ర సిద్ధాంతః. తథా సతి ప్రకృతే వైయాకరణైః అపభ్రంశేషు శక్తిస్వీకారాత్ తేషామపి వృత్త్యా అర్థబోధకత్వరూపం అర్థవత్వం అస్తి తేషామపి ప్రాతిపదిక సంజ్ఞాపప్తిః ఇదమేవ బాధకం. ఇది అపభ్రంశేషు శక్తిస్వీకారే ఇదమేవ బాధకం స్యాత్. అత్ర ఏవం శంకాయాం కేచన ఇష్టాపప్త్యా పరిహరంతి. యతః అపభ్రంశానాం శక్తిరిష్యతే చేత్ తత్ ప్రయుక్త ప్రాతిపదిక సంజ్ఞా స్వీకారే కిం బాధకం? ప్రాతిపదిక సంజ్ఞాపి ఇష్యతే ఏవ. న కేవలం అస్మాకం ఇచ్ఛా తత్ర కారణం, మహాభాష్య ప్రమాణమపి వర్తతే ఇది ప్రమాణమపి ప్రదర్శయంతి. కిం తత్ ప్రమాణం? పస్పశాహ్నికే మహాభాష్యే యర్వాణః తర్వాణః ఇతి యద్వా నః ఇతి సాధుశబ్దస్య అపభ్రంశభూతాత్ యర్వాణః ఇతి నకారాంతాత్ సువిభక్తిః దృశ్యతే. యది ప్రాతిపదికత్వమేవ నేష్యేత తర్हि ప్రాతిపదికత్వస్యైవ అభావేన సుబుత్పత్తిరేవ అసంగతా స్యాత్. యర్వాణః తర్వాణః ఇత్యనయోః ప్రథమా బహువచనాంతత్వస్వీకారాదేవ యర్వాణస్తర్వాణో నామ ఋషయో బభూవుః. బభూవుః ఇతి బహువచనప్తి తిঙంతేన సహ సామానాధికరణ్యమపి యుజ్యతే. ఇది ప్రాతిపదిక సంజ్ఞాపత్తౌ ఇష్టాపత్తిం కుర్వతాం అభిప్రాయః. అస్మిన్ పక్షే అయమేకః ప్రశ్నः స్యాత్. అసాధుశబ్దాత్ యది సువిభక్తిః తర్హి శాస్త్ర విషయత్వాత్ తస్యాపి సాధుత్వం ప్రసజ్యేత ఇది చేత్ తథా న మంతవ్యం. యతోహి ప్రకృతి ప్రత్యయయోః ఉభయోరపి శాస్త్ర విషయత్వే సత్యేవ సాధుత్వం స్వీకారాత్. ప్రకృతే తు కేవలం ప్రత్యయస్యైవ శాస్త్ర విషయత్వం సంపన్నం నతు ప్రకృతేరపి ఇది న దోషః. అన్యే తావత్ ప్రాతిపదిక సంజ్ఞాం నేచ్ఛంతి. తన్మతే తర్హి అపభ్రంశానాం శక్తిస్వీకారే ప్రాతిపదిక సంజ్ఞాపప్తిరూపో దోషः కథం పరిహ్రియతే ఇది చేత్ తైః ఏవముచ్యతే.
साध्वनुशासने अत्र शास्त्रे इति महाभाष्यवचनात् इदं शास्त्रं कीदृशं साध्वनुशासनम् इति साध्वनुशासने अत्र शास्त्रे इति महाभाष्यवचनात् लभ्यते। तस्मात् अर्थवदधातुरप्रत्ययः प्रातिपदिकमिति सूत्रेऽपि यतः शास्त्रं साध्वनुशासनपरं तस्मादर्थवत्वेन साधूनामेव प्रातिपदिकसंज्ञाविधौ उद्देश्यत्वं स्वीक्रियते। अतः साधुशब्दादेव विभक्त्युत्पत्तिः कर्तव्या, असाधुशब्दात् तु नैव विभक्तिः कार्या। अतः यर्वाणः इति विभक्त्युत्पत्तिरप्यसाधुरेवेति एतेषां वादः। तत्र कश्चन नियमः एतैः प्रदर्श्यते, नापि प्रकृतिः प्रयोक्तव्या नापि प्रत्ययः प्रयोक्तव्यः केवलेन, उभयोरपि मिलित्वैव प्रयोगः कर्तव्यः इति कश्चन नियमः भाष्यकृता अन्यत्र प्रदर्शितः। तर्हि प्रकृत्युद्देश्येनैव प्रत्ययानां विधानात् प्रकृतिं विना प्रत्ययस्य प्रयोगः असाधुः। अतः किमस्य ऊरुद्वयसम् इति प्रयोक्तव्ये ऊरु इति प्रकृतिं परित्यज्य किमस्य द्वयसम् इति केवल प्रत्ययस्य प्रयोगः असाधुः इति परश्चेति सूत्रे भाष्ये महाभाष्यकृता प्रतिपादितमस्ति। एवञ्च अर्थवत् सूत्रे साधुशब्दानामेव प्रकृतित्वेन स्वीकारात् अपभ्रंशस्य न प्रकृतित्वमिति न केवलं तस्य प्रयोगो भवति नापि प्रत्ययेन सह तस्य प्रयोगो भवति। तथा भवति चेत् तस्य प्रयोगे न केवलं तस्य प्रयोगे साधुत्वमिति नैव दोषः। साधुशब्दानामेव प्रकृतित्वेन स्वीकारात् अपभ्रंशस्य प्रकृतित्वमेव नास्ति इति न तस्य केवलप्रयोगार्हत्वं नापि प्रत्ययेन सह वा प्रयोगार्हत्वम्। अतः अस्मन्मते नाम अपभ्रंशे शक्तिं स्वीकृत्य तेषां प्रातिपदिकसंज्ञां ये नेच्छन्ति तेषां मते इत्यर्थः। तेषां मतेपि कोऽपि दोषो नास्ति। एवं रीत्या प्रातिपदिकसंज्ञा परिहर्तुं शक्यते इत्यभिप्रायः। एतावता प्रबन्धेन नवसु पाठेषु अद्यतनः यः पाठः वर्तते तमप्यन्तर्भाव्य नवसु पाठेषु शक्तिमधिकृत्य महान् विचारः कृतः। शक्तेः स्वरूपं, शक्तेः ग्राहकं, शक्तेः आश्रयश्चेति। इदानीम् एवं निरूपिता शक्तिः कतिविधा इति विशेषजिज्ञासायां शक्तेः विभागप्रतिपादनद्वारा शमयति नागेशः, तां शङ्कां शमयति। तथा हि शक्तिः चतुर्विधा वर्तते। रूढिः, योगः, योगरूढिः, यौगिकरूढिश्चेति। यत्र अवयवशक्ति नैरपेक्ष्येन समुदायमात्रशक्तिः सा शक्तिः रूढिः इत्यभिधीयते। तदेव अनूदितं नागेशेन शास्त्रकृत् कल्पित अवयवार्थ अप्रतीतौ यत्किञ्चिदर्थनिरूपितं प्रकृतिप्रत्यय समुदायमात्रे बोधकत्वं तत् पदे सा तदर्थनिरूपिता शक्तिः, तत्पदे सा तदर्थनिरूपिता शक्तिरिति। तस्यैव सुलभरीत्या परिष्कारस्तु इत्थं कर्तुं शक्यते। प्रकृति प्रत्ययार्थबोधकत्व असमानाधिकरण यत्किंचिदर्थनिरूपिता या शक्तिः सा रूढिरिति। यथा मणिः नूपुर इति उदाहरणद्वयम्। शब्दार्थक भौवादिक मणधातोः औणादिके इनि प्रत्यये मणिरिति रूपं निष्पद्यते। एवं नुस्तुतौ इति धातोः नुवनं नूः संपदादित्वात् क्विपि नूः इति जायते। पुर अग्रगमने इत्यस्मात् इगुबुधाज्ञाप्रीकिरः कः इति कप्रत्यये पुरः इति जायते। नुमः पुरः
नूपुरः इति मणिः इति शब्दस्य नूपुर इति शब्दस्य निष्पत्तिक्रमः निष्पत्तेः प्रक्रिया। नहीमौ शब्दौ शब्दकर्तृरूपार्थं स्तुतिसम्बन्ध्यग्रगमनकर्तारं वा बोधयतः किन्तु रत्नं भूषणविशेषञ्च बोधयत इति रूढिशक्तिवत्वम् अनयोः। द्वितीया शक्तिर्भवति यौगिकी इति। तस्योदाहरणं तु पाचकादिपदं। यत्र समुदायार्थप्रतीतिं विना केवलम् अवयवार्थमात्रप्रतीतिः तत्र यौगिकी शक्तिरिति। तदेवोक्तं नागेशेन शास्त्रकल्पित अवयवार्थमात्रप्रतीतौ योगशक्तिरिति। पाचकपदे पचधातुना उपस्थापिता क्रिया प्रत्ययेन उपस्थापितः कर्ता आहत्य पाकानुकूलकर्ता इति बोधः। तत्र समुदाय अर्थप्रतीतिमन्तरा अवयवार्थप्रतीतिमात्रमस्ति। तादृशेषु स्थलेषु यौगिकी शक्तिरिति कथ्यते। यत्र तु अवयवार्थप्रतीतिरपि भवति समुदायार्थप्रतीतिरपि भवति समुदायार्थस्तु अवयवार्थं प्रति विशेष्यतया च अन्वितो भवति तादृशे स्थले योगरूढिरिति कथ्यते। यथा पंकजपदे तत्र च पंकेति उपपदात् ज इति कृदन्ताच्च पंकजनिकर्तृ इति बोधो भवति। अयञ्च अवयवार्थः समुदायात्तु पद्मरूपार्थः प्रतीयते। तच्च पद्मं पंकजनिकर्तृरूपार्थं प्रति विशेष्यम्। एवञ्च पंकजशब्दात् पंकजनिकर्तृपद्मम् इति बोधो भवति। अतः भवति योगरूढिशक्तेः उदाहरणमिदम्। एतदेव अभिप्रेत्य उक्तं नागेशेन शास्त्रकल्पित अवयवार्थान्वित विशेष्यभूतार्थनिरूपितं समुदाये बोधकत्वं सा योगरूढिरिति। पंकज अनयोः शब्दयोः शास्त्रेण कल्पितः कश्चन अर्थोऽस्ति। तेन अर्थेन अन्वितः विशेष्यभूतः अर्थः पद्मरूपार्थः तं निरूपितं बोधकत्वं समुदाये वर्तते इति कृत्वा योगरूढेरुदाहरणं भवति। चतुर्थी भवति यौगिकरूढिरिति। अत्रास्ति कश्चन विशेषः। यत्र अवयवशक्त्या कस्यचनार्थविशेषस्य प्रतीतिः रूढिशक्त्या कस्यचनार्थविशेषस्य प्रतीतिः उभयोरप्यर्थयोः परस्परम् अन्वयोऽपि न भवति तत्र यौगिकरूढिरिति व्यवहारः। यथा अश्वगन्धा इति शब्दविशेषेण रूढिशक्त्या औषधिविशेषो बोध्यते। योगशक्त्या तु अश्वसम्बन्धवत्तया वाजिशाला बोध्यते। परस्परम् अन्वयोऽपि नास्ति अतो भवति तद् यौगिकरूढेरुदाहरणम्। अत्र काचन शंका भवति। पंकजशब्दात् पंकजनि कर्तृत्वरूप अवयवशक्तिमात्रमादाय कुमुदादेः बोधः कुतो न स्यात् इति प्रश्नः क्रियेत। तदा तत्र पंकजशब्दे रूढिशक्तिरप्यस्ति। रूढिः शक्तिः योगशक्तिं प्रतिबध्नाति इति स्वीकृत्य समाधेयम्। तथा सति तत्र रूढिशक्त्या पद्ममपि बुध्यते इति सा शक्तिः केवल योगशक्तिं प्रतिबध्नाति। अतः तन्मात्रमादाय न कुमुदादेर्बोधः इति वारयितुं शक्यते। एवं सति अश्वगन्धाशब्देऽपि रूढिशक्तेः सत्वात् कथं योगशक्तिमादाय वाजिशाला बोध इति स्यात् इति प्रश्नः भवेत्। अत्रोच्यते रूढिः योगापहारिणी इति अभियुक्तोक्त्या रूढेः बलीयस्त्वात् रूढिशक्तिः योगशक्तिं प्रतिबध्नाति इत्युच्यते। तस्याः
तथा प्रतिबंधकत्वस्वीकारे न केवलम् अभियुक्तोक्तिः प्रमाणम् अपितु काचन युक्तिरपि वर्तते। तन्मूलिकैव अभियुक्तानाम् उक्तिश्च। रूढेः बलवत्वे बीजं तु अवयवार्थ अनुसन्धानमूलक योगार्थापेक्षया प्रथमोपस्थितत्वमेव। तेन कारणेन यद् बलवत्वमस्ति तत्तु तत्र योगार्थप्रतीतये प्रकरणादिकं नास्ति तत्रैव। एवञ्च शीघ्रोपस्थितिकत्वरूपकारणेन यत् बलवत्वं रूढिशक्तेः वर्तते तादृशबलवत्वं योगार्थप्रतीतये यत्र प्रकरणादिकं सहकारी नास्ति तत्रैव बलवत्वम्। यदि योगार्थप्रतीतये प्रकरणादिकं स्यात् तदा रूढेः प्रतिबन्धकत्वं नास्ति। अतः अश्वगन्धा इति शब्दात् योगार्थप्रतीतये प्रकरणस्य सत्वात् न तया शक्त्या योगशक्तिः प्रतिबध्यते, अतो न दोषः। अस्य पाठस्य अयम् अन्तिमः अंशः शक्तिनियन्त्रकनिरूपणम् इति। एतावता शक्तिप्रकरणम् अधिकृत्य सर्वेप्यंशाः बोधिताः। शक्तिस्वरूपं, शक्तिग्राहकं, शक्तेराश्रयः, शक्तेः चातुर्विध्यमिति। इदानीं काचन शङ्का भवति यत् यत्र एकस्यैव शब्दस्य अनेके अर्थाः प्रसिद्धाः तत्र तच्छब्दश्रवणेन समेषाम् अर्थानाम् उपस्थितौ को ग्राह्य इति निर्णयः कथं कर्तुं शक्यते? अयं शब्दः नानार्थेषु शक्तश्चेदपि प्रकृते वाक्ये तु अस्य शब्दस्य अत्रैव शक्तिः इति शक्तिनियन्त्रणं कथं भवति इति। यथा सैन्धवमानय इत्यादिषु तत्र सैन्धवशब्दस्य लवनेऽपि शक्तत्वात् अश्वेऽपि शक्तत्वात् कोऽर्थः ग्राह्यः इति संशये संशयः अवश्यं जायते। तत्परिहाराय शास्त्रज्ञैः शक्तिनियन्त्रकाः केचन स्वीकृताः। यद्बलात् नानार्थकशब्दानां स्थलविशेषे अर्थविशेषस्यैव नियन्त्रणं कर्तुं शक्यते। तथा च शक्तिनियन्त्रकाः 21 वर्तन्ते। ते च संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गं शब्दस्यान्यस्य सन्निधिः सामर्थ्यमौचिती देशः कालो व्यक्तिस्वरादयः शब्दार्थस्यानवच्छेदे विशेषस्मृतिहेतवः। संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गं शब्दस्यान्यस्य सन्निधिः सामर्थ्यमौचिती देशः कालो व्यक्तिस्वरादयः शब्दार्थस्यानवच्छेदे विशेषस्मृतिहेतवः। ये ते संयोगादयः शब्दार्थस्य अनवच्छेदे संदेहे सति तदपाकरणद्वारेण विशेषस्मृतिहेतवः निर्णयहेतव इत्यर्थः। उपस्थितानाम् अनेकेषाम् अर्थानां मध्ये एकस्मिन्नेवार्थे वक्तुस्तात्पर्यमस्तीति निर्णयद्वारा तन्मात्रबोधजनका इति श्लोकस्य भावः। एकैकस्य उदाहरणं विवरणं सोदाहरणमिदानीं पश्यामः। एतेषु शक्तिनियन्त्रकेषु प्रथमः संयोगः। यदि हरिं पश्य इति वाक्ये प्रयुक्ते सति हरिशब्दस्य विष्णौ इन्द्रे सिंहे च शक्तत्वात् कं पश्य इति संशयो बाधते। यदि सशङ्खं हरिं पश्येति प्रयोगे कृते सति शङ्खसंयोगः विष्णावेव सम्भवति इति हेतोः प्रकृते हरिशब्दस्य विष्णावेव तात्पर्यम् इति शङ्खसंयोगः शक्तिं नियन्त्रयति। एवं विशङ्खहरिं पश्य इत्यत्रापि हरिशब्दस्य विष्णावेव शक्तिरिति विशङ्खशब्देन उक्तात् वियोगात् ज्ञातुं शक्यते। यत्र संयोगस्य प्रसक्तिरस्ति तत्रैव विप्रयोगोऽपि जायते।
परस्पर असंयुक्तयोः कदापि वियोगो न भवति। अतः विशङ्खम् इति शब्देन प्रतीतः वियोगः विष्णावेव शक्तिं नियन्त्रयति। तृतीयं नियन्त्रकमस्ति साहचर्यम् इति। अत्र साहचर्यम् इत्यस्य सादृश्यम् इति अर्थः। रामलक्ष्मणौ इति प्रयोगे किं रामशब्देन दशरथापत्यं ग्राह्यम् उत जामदग्न्यो ग्राह्यः उत बलरामो वा ग्राह्य इति संशये लक्ष्मणेन सह सादृश्यं दशरथापत्यस्यैव वर्तते इति रामशब्दः तत्रैव शक्तः इति शक्तिं नियन्त्रयति साहचर्यम्। एवं सैन्धवमानय इति वाक्यप्रयोगः प्रकरणस्य शक्तिनियन्त्रकत्वे भवत्युदाहरणम्। तथा हि तत्र सैन्धवशब्दस्य अर्थद्वये शक्तत्वात् को ग्राह्य इति संशये तत्र प्रकरणं शक्तिं नियन्त्रयति। यदि भोजनप्रकरणं चेत् तर्हि सैन्धवशब्दस्य लवने शक्तिरिति, युद्धप्रकरणं चेत् तर्हि अश्वे शक्तिरिति। एवं रामो जामदग्न्य इति प्रयोगे जामदग्न्य इति शब्दस्य जमदग्नेरपत्यमित्यर्थः। अतः राम इत्यनेन समानाधिकरणतया प्रयुक्तत्वात् रामोऽत्र परशुरामे एव शक्तः इति शब्दान्तरस्य सान्निध्यात् ज्ञायते। अतो भवत्येतत् शब्दस्य अन्यस्य सन्निधिरित्यस्य उदाहरणम्। अभिरूपाय कन्यादेया इति प्रयोगे अभिरूपायेति विशेषणं व्यर्थम्। यतो हि सर्वेपि पितरः स्वकन्याम् अभिरूपायैव दातुमिच्छन्ति, कोऽपि विरूपाय न दातुमिच्छति। एवं सति पुनः अभिरूपाय कन्यादेया इति विशेषणसामर्थ्यात् अभिरूपतराय कन्यादेह अभिरूपतराय कन्यादेया इत्यर्थं गमयति। अतः अत्र अभिरूपशब्दः अभिरूपतरे शक्तः इति शब्दस्य सामर्थ्यात् ज्ञातुं शक्यते। इदं सामर्थ्यं शक्तिनियन्त्रकमित्यस्य उदाहरणम्। एवमेव परमेश्वरशब्दः सामान्यतया ईश्वरे शक्तः, सन्दर्भविशेषेषु राज्ञिशक्तः। तथा सति भाप्त्यत्र परमेश्वरः इति वाक्ये परमेश्वरशब्देन को ग्राह्य इति संशयस्तु जायते एव। तत्रोच्यते भाप्त्यत्र अत्र इति सप्तम्यन्तपदेन देशः विवक्षितः। देशे परमेश्वरस्तावत् राजैव भवति इति राजा उच्यते। एवं प्रकृतोदाहरणं देशस्य शक्तिनियामकत्वे संगच्छते। एवं चित्रभानुर्भाति इति प्रयोगे चित्रभानुशब्देन सूर्यो वा चन्द्रो वा ग्राह्य इति प्रश्ने यदि रात्रौ अयं प्रयोगः तर्हि चन्द्रो भाति इत्यर्थः, यदि दिवा अयं प्रयोगश्चेत् तर्हि सूर्योऽर्थ इति कालविशेषोऽत्र शक्तिं नियमयति। एवं रीत्या अनेकेषां शक्तिनियन्त्रकाणाम् उदाहरणानि मूले प्रदर्शितानि। तत्र नातीव विशेषाभावात् अत्र नोपस्थाप्यन्ते। जिज्ञासुभिः छात्रैः मूलं वीक्ष्य ज्ञातव्यानि इति उच्यते। प्रिय छात्राः, एतावता अस्य पाठस्य अन्तिमोऽप्यंशः समाप्तः। अस्य अन्तिमस्य पाठस्य सिंहावलोकनन्यायेन सारं पश्यामः। पाठोऽयं शक्तिप्रकरणस्य अन्तिमः। सर्वेऽप्यंशाः विगतेषु पाठेषु एव निरूपिता इति अवशिष्टांशमात्रमत्र बोध्यते इति हेतोः परिशिष्टनिरूपणम् इति शीर्षकं प्रदत्तम्। पाठे चात्र अपभ्रंशे शक्तिसाधनाय विगतेषु पाठेषु अप्रदर्शिताः काश्चन युक्तयः प्रदर्शिताः। एवं साधुभिरेव भाषितव्यम् इति, अन्यथा धर्मो न स्यात् इत्यत्र मीमांसा संवादोऽपि प्रदर्शितः। अनन्तरं शक्तिः कतिविधेति शङ्कायां शक्तेः चातुर्विध्यं सोदाहरणं निरूपितम्। नानार्थकस्थलेषु
एकस्यैव शब्दस्य अनेके अर्थाः भवन्ति इति प्रयोगे अनेके अर्थाः भवन्तीति प्रयोगे घटकस्य नानार्थकशब्दस्य को अर्थो ग्राह्य इति संशये तेषु स्थलविशेषेषु अस्य शब्दस्य अत्रैव शक्तिरिति शक्तिं नियमयितुं केचन शक्तिनियामकाः शास्त्रज्ञैः स्वीकृताः तेषां प्रत्येकं सोदाहरणं निरूपणं च कृतमस्ति अस्मिन् पाठे। एतावता पाठोऽयं समाप्तिमेति तावता शक्तिप्रकरणमपि समाप्तिमेति किन्तु लक्षणाव्यञ्जना इति अंशद्वयम् अवशिष्टमिति पत्रं तावदनुवर्तते शक्तिप्रकरणमात्रं समाप्तिमेति। एतावता अद्यतनपाठात् विरम्यते। नमस्कारः।